सर्वत्र गोविन्दनामसङ्कीर्तनं गोविन्द गोविन्द। नारायण अखिलगुरो भगवन्नमस्ते। नमस्ते दशकं 21 नववर्षाणि सप्तद्वीप आदयः च। मध्योद्भवे भुवैला मध्योद्भवे भुवैला वृतनां निवर्षे वृतनां निवर्षे मध्योद्भवे भुवैला मध्योद्भवे भुवैला वृतनां निवर्षे वृतनां निवर्षे गौरी प्रधानवनिता गौरी प्रधानवनिता जनमात्रभाजी जनमात्रबाजी गौरी प्रधानवनिता गौरी प्रधानवनिता जनमात्रभाजी जनमात्रबाजी शर्वेण मन्त्रनुतिभिः सर्वेण मन्त्रनुदिभिः समुपास्यमानम् समुपास्यमानम् शर्वेण मन्त्रनुतिभिः सर्वेण मन्त्रनुदिभिः समुपास्यमानम् समुपास्यमानम् सङ्कर्षणात्मकमधीश सङ्कर्षणात्मकमधीश वरसंश्रये त्वाम् वरसंश्रये त्वाम् सङ्कर्षणात्मकमधीश सङ्कर्षणात्मकमधीश वरसंश्रये त्वाम् वरसंश्रये त्वाम् मध्योद्भवे भुवैला वृतनां निवर्षे मध्योद्भवे भुवैला वृतनां निवर्षे गौरी प्रधानवनिता जनमात्रभाजी गौरी प्रधानवनिता जनमात्रबाजी शर्वेण मन्त्रनुतिभिः समुपास्यमानम् सर्वेण मन्त्रनुदिभिः समुपास्यमानम् सङ्कर्षणात्मकमधीश्वर संश्रये त्वाम् सङ्कर्षणात्मकमधीश्वर संश्रये त्वाम् मध्योद्भवे भुवैला वृतनां निवर्षे गौरी प्रधानवनिता जनमात्रभाजी शर्वेण मन्त्रनुतिभिः समुपास्यमानम् सङ्कर्षणात्मकमधीश्वर संश्रये त्वाम् भद्राश्वनामकैला भद्राश्वनामकैला वृतपूर्ववर्षे ऋतपूर्ववर्षे भद्राश्वनामकैला भद्राश्वनामकैला वृतपूर्ववर्षे ऋतपूर्ववर्षे भद्रश्ववोऽपि परिणूयमानम् परिणूयमानम् भद्रश्ववोऽपि परिणूयमानम् परिणूयमानम् कल्पान्तगूढनिगमो अल्पान्तकूटनिगमो धरणप्रवीणम् धरणप्रवीणम् कल्पान्तगूढनिगमो कल्पान्तकूटनिगमो धरणप्रवीणम् धरणप्रवीणम् ध्यायामि देवहयशीर् ध्यायामि देवायशेर् शतनुं भवन्तम् शतनुं भवन्तम् ध्यायामि देवहयशीर् ध्यायामि देवायशेर् शतनुं भवन्तम् शतनुं भवन्तम्
भद्राश्वनामकैलावृतपूर्ववर्षे भद्राश्वनामकैला वृतपूर्ववर्षे भद्रश्रवोभिरुषिभेर्परिणूयमानम् भद्रश्ववोऽपि ऋषिभिर्परिणूयमानम् कल्पान्तगूढनिगमोद्धरणप्रवीणम् कल्पान्तकूटनिगमोत्तरणप्रवीणम् ध्यायामि देवहयशीर्षतनुं भवन्तम् ध्यायामि देवहयशीर्षतनुं भवन्तम् भद्राश्वनामकैलावृतपूर्ववर्षे भद्रश्रवोभिऋषिभेर्परिणूयमानम् कल्पान्तगूढनिगमोद्धरणप्रवीणम् ध्यायामि देवहयशीर्षतनुं भवन्तम् ध्यायामि दक्षिणगते ध्यायामि दक्षिणगते हरिवर्षवर्षे हरिवर्षवर्षे ध्यायामि दक्षिणगते ध्यायामि दक्षिणगते हरिवर्षवर्षे हरिवर्षवर्षे प्रह्लादमुख्यपुरुषैः प्रह्लादमुख्यपुरुषैः परिसेव्यमाणम् परिसेव्यमाणम् प्रह्लादमुख्यपुरुषैः प्रह्लादमुख्यपुरुषैः परिसेव्यमाणम् परिसेव्यमाणम् उत्तुङ्गशान्तधवला उत्तुङ्गशान्ततवला कृतिमेकशुद्ध कृतिमेघशुद्ध उत्तुङ्गशान्तधवला उत्तुङ्गशान्तधवला कृतिमेकशुद्ध कृतिमेघशुद्ध ज्ञानप्रदं नरहरिम् ज्ञानप्रदं नरहरिम् भगवन् भवन्तम् भगवन् भवन्तम् ज्ञानप्रदं नरहरिम् ज्ञानप्रदं नरहरिम् भगवन् भवन्तम् भगवन् भवन्तम् ध्यायामि दक्षिणगते हरिवर्षवर्षे ध्यायामि दक्षिणगते हरिवर्षवर्षे प्रह्लादमुख्यपुरुषैः परिसेव्यमाणम् प्रह्लादमुख्यपुरुषैः परिसेव्यमाणम् उत्तुङ्गशान्तधवलाकृतिमेकशुद्ध उत्तुङ्गशान्ततवला कृतिमेघशुद्ध ज्ञानप्रदं नरहरिं भगवन् भवन्तम् ज्ञानप्रदं नरहरिम् भगवन् भवन्तम् ध्यायामि दक्षिणगते हरिवर्षवर्षे प्रह्लादमुख्यपुरुषैः परिसेव्यमाणम् उत्तुङ्गशान्तधवलाकृतिमेकशुद्ध ज्ञानप्रदं नरहरिं भगवन् भवन्तम् वर्षे प्रतीचिललितात् वर्षे प्रदीचिललितात् मणिकेतुमाले मणिकेतुमाले वर्षे प्रतीचिललितात् वर्षे प्रदीचिललितात् मणिकेतुमाले मणिकेतुमाले लीलाविशेषललित लीलाविशेषललित स्मितशोभनाङ्गम् स्मितशोभनाङ्गम् लीलाविशेषललित लीलाविशेषललित स्मितशोभनाङ्गम्
लक्ष्म्या प्रजापतिसुतैश्च निषेव्यमाणम् निषेव्यमाणम् लक्ष्म्या प्रजापतिसुतैश्च लक्ष्म्या प्रजापतिसुतैश्च निषेव्यमाणम् निषेव्यमाणम् तस्याः प्रियाय धृतका तस्या प्रियाय धृतका मतनुं भजे त्वाम् मतनुं भजे त्वाम् तस्याः प्रियाय धृतका तस्या प्रियाय धृतका मतनुं भजे त्वाम् मतनुं भजे त्वाम् वर्षे प्रतीचिललितात्मनिकेतुमाले वर्षे प्रदीचिललितात्मनिकेतुमाले लीलाविशेषललितस्मितशोभनाङ्गम् लीलाविशेषललितस्मितशोभनाङ्गम् लक्ष्म्या प्रजापतिसुतैश्च निषेव्यमाणम् लक्ष्म्या प्रजापतिसुतैश्च निषेव्यमाणम् तस्याः प्रियाय धृतकामतनुं भजे त्वाम् तस्या प्रियाय धृतकामतनुं भजे त्वाम् वर्षे प्रतीचिललितात्मनिकेतुमाले लीलाविशेषललितस्मितशोभनाङ्गम् लक्ष्म्या प्रजापतिसुतैश्च निषेव्यमाणम् तस्याः प्रियाय धृतकामतनुं भजे त्वाम् रम्येऽप्युदीचि खलु रम्यक रम्येऽप्युदीचि खलु रम्यक नाम्नि वर्षे नाम्नि वर्षे रम्येऽप्युदीचि खलु रम्यक रम्येऽप्युदीचि खलु रम्यक नाम्नि वर्षे नाम्नि वर्षे तद्वर्षनाथमनुवर्य तद्वर्षनादमनुवर्य सपर्यमाणम् सपर्यमाणम् तद्वर्षनाथमनुवर्य तद्वर्षनादमनुवर्य सपर्यमाणम् सपर्यमाणम् भक्तैकवत्सलममत् भक्तैकवत्सलममत् सुरहृत्सुभान्तम् सुरहृत्सुपान्तम् भक्तैकवत्सलममत् भक्तैकवत्सलममत् सुरहृत्सुभान्तम् सुरहृत्सुपान्तम् मत्स्याकृतिं भुवननाथ मत्स्याकृतिं भुवननाथ भजे भवन्तम् भजे भवन्तम् मत्स्याकृतिं भुवननाथ मत्स्याकृतिं भुवननाथ भजे भवन्तम् भजे भवन्तम् रम्येऽप्युदीचि खलु रम्यकनाम्नि वर्षे रम्येऽप्युदीचि खलु रम्यक नाम्नि वर्षे तद्वर्षनाथमनुवर्य सपर्यमाणम् तत्वर्षनाथमनुवर्य सपर्यमाणम् भक्तैकवत्सलममत्सुरहृत्सुभान्तम् भक्तैकवत्सलममत् सुरहृत्सुपान्तम् मत्स्याकृतिं भुवननाथ भजे भवन्तम् मत्स्याकृतिं भुवननाथ भजे भवन्तम् रम्येऽप्युदीचि खलु रम्यकनाम्नि वर्षे तद्वर्षनाथमनुवर्य सपर्यमाणम् भक्तैकवत्सलममत्सुरहृत्सुभान्तम् मत्स्याकृतिं भुवननाथ भजे भवन्तम् वर्षे हिरण्मयसमाः
वर्षे हिरण्मयसमा वयमौत्तराहम् वयं हौतराहं वर्षे हिरण्मयसमाः वर्षे हिरण्मयसमा वयमौत्तराहम् वयं हौतराहम् आसीनमद्रिधृतिकर् आसीनमद्रिधृतिकर् मठकामठाङ्गम् मटकामटाङ्गम् आसीनमद्रिधृतिकर् आसीनमद्रिधृतिकर् मठकामठाङ्गम् मटकामटाङ्गम् संसेवते पितृगण संसेवते पितृगण प्रवरोर्यमायम् प्रवरोर्यमायम् संसेवते पितृगण संसेवते पितृगण प्रवरोर्यमायम् प्रवरोर्यमायम् तन्त्वां भजामि भगवन् त्वं त्वां भजामि भगवन् परचिन्मयात्मन् परचिन्मयात्मन् तन्त्वां भजामि भगवन् तं त्वां भजामि भगवन् परचिन्मयात्मन् परचिन्मयात्मन् वर्षे हिरण्मयसमाह्वयमौत्तराहम् वर्षे हिरण्मयसमा वयं हौतराहम् आसीनमद्रिधृतिकर्मठकामठाङ्गम् आसीनमद्रिधृतकर्मटकामटाङ्गम् संसेवते पितृगणप्रवरोर्यमायम् संसेवते पितृगणप्रवरोर्यमायम् तन्त्वां भजामि भगवन् परचिन्मयात्मन् त्वं त्वां भजामि भगवन् परचिन्मयात्मन् वर्षे हिरण्मयसमाह्वयमौत्तराहम् आसीनमद्रिधृतिकर्मठकामठाङ्गम् संसेवते पितृगणप्रवरोर्यमायम् तन्त्वां भजामि भगवन् परचिन्मयात्मन् किं चोत्तरेषु कुरुषु किञ्चोत्तरेषु कुरुषो प्रियया धरण्या प्रिययादरण्या किञ्चोत्तरेषु कुरुषु किञ्चोत्तरेषु कुरुषो प्रियया धरण्या प्रिययादरण्या संसेवितो महितमन्त्र संसेवितो महितमन्त्र नुतिप्रभेदैः नुदिप्रभेदैः संसेवितो महितमन्त्र संसेवितो महितमन्त्र नुतिप्रभेदैः नुदिप्रभेदैः दंष्ट्राग्रघृष्टघणपृष्ठ संष्ट्राकृष्टगणपृष्ट गरिष्ठवर्ष्मा गरिष्ठवश्मा दंष्ट्राग्रघृष्टघणपृष्ठ दंष्ट्राग्रकृष्टगणपृष्ट गरिष्ठवर्ष्मा गरिष्ठवर्ष्मा त्वं पाहि विज्ञनुतयज्ञ त्वं पाहि विज्ञानुतयज्ञ वराहमूर्ते वराहमूर्ते त्वं पाहि विज्ञनुतयज्ञ
त्वं पाहि विज्ञानुतयज्ञ वराहमूर्ते वराहमूर्ते किञ्चोत्तरेषु कुरुषु प्रियया धरण्या किञ्चोत्तरेषु कुरुषु प्रियया धरण्या संसेवितो महितमन्त्रनुतिप्रभेदैः संसेवितो महितमन्त्रनुदिप्रभेदैः दंष्ट्राग्रघृष्टघणपृष्ठगरिष्ठवर्ष्मा दंष्ट्राग्रकृष्टघनभृष्टगरिष्ठवर्ष्मा त्वं पाहि विज्ञनुतयज्ञवराहमूर्ते त्वं पाहि विज्ञनुतयज्ञवराहमूर्ते किञ्चोत्तरेषु कुरुषु प्रियया धरण्या संसेवितो महितमन्त्रनुतिप्रभेदैः दंष्ट्राग्रघृष्टघणपृष्ठगरिष्ठवर्ष्मा त्वं पाहि विज्ञनुतयज्ञवराहमूर्ते यां यां दिशं भजति किम् यां यां दिशं भजति किम् पुरुषाख्यवर्षे पुरुषाख्यवर्षे यां यां दिशं भजति किम् यां यां दिशं भजति किम् पुरुषाख्यवर्षे पुरुषाख्यवर्षे संसेवितो हनुमता संसेवितो हनुमता दृढभक्तिभाजा दृढभक्तिभाजा संसेवितो हनुमता संसेवितो हनुमता दृढभक्तिभाजा दृढभक्तिभाजा सीताभिरामपरमात् सीताभिराम परमात् भूतरूपशाली उदरूपशाली सीताभिरामपरमात् सीताभिराम परमात् भूतरूपशाली उदरूपशाली रामात्मकः परिलसन् रामात्मकः परिलसन् परिपाहि विष्णो परिपाहि विष्णो रामात्मकः परिलसन् रामात्मकः परिलसन् परिपाहि विष्णो परिपाहि विष्णो यां यां दिशं भजति किं पुरुषाख्यवर्षे यां यां दिशं भजति किं पुरुषाख्यवर्षे संसेवितो हनुमता दृढभक्तिभाजा संसेवितो हनुमता दृढभक्तिभाजा सीताभिरामपरमाद्भुतरूपशाली सीताभिराम परमात् उदरूपशाली रामात्मकः परिलसन् परिपाहि विष्णो रामात्मकः परिलसन् परिपाहि विष्णो यां यां दिशं भजति किं पुरुषाख्यवर्षे संसेवितो हनुमता दृढभक्तिभाजा सीताभिरामपरमाद्भुतरूपशाली रामात्मकः परिलसन् परिपाहि विष्णो श्रीनारदेन सह भारत श्रीनारदेन सह भारत खण्डमुख्यैः खण्डमुख्यैः श्रीनारदेन सह भारत श्रीनारदेन सह भारत खण्डमुख्यैः खण्डमुख्यैः त्वं साङ्ख्ययोगनुतिभिर् त्वं साङ्ख्ययोगनुदिभिर् समुपास्यमानः समुपास्यमानः त्वं साङ्ख्ययोगनुतिभिः
त्वं साङ्ख्ययोगनुदिभिः समुपास्यमानः समुपास्यमानः आकल्पकालमिह साधु आकल्पकालमिह साधु जनाभिरक्षी जनाभिरक्षी आकल्पकालमिह साधु आकल्पकालमिह साधु जनाभिरक्षी जनाभिरक्षी नारायणो नरसकः नारायणो नरसकः परिपाहि भूमन् परिपाहि भूमन् नारायणो नरसकः नारायणो नरसकः परिपाहि भूमन् परिपाहि भूमन् श्रीनारदेन सह भारतखण्डमुख्यैः श्रीनारदेन सह भारतकण्ठमुख्यैः त्वं साङ्ख्ययोगनुतिभिः समुपास्यमानः त्वं साङ्ख्ययोगनुदिभिः समुपास्यमानः आकल्पकालमिह साधु जनाभिरक्षी आकल्पकालमिह साधु जनाभिरक्षी नारायणो नरसकः परिपाहि भूमन् नारायणो नरसकः परिपाहि भूमन् श्रीनारदेन सह भारतखण्डमुख्यैः त्वं साङ्ख्ययोगनुतिभिः समुपास्यमानः आकल्पकालमिह साधु जनाभिरक्षी नारायणो नरसकः परिपाहि भूमन् प्लाक्षेर्करूपमहिषाल् लाक्षेर्करूपमहिषाल् मलयिन्दुरूपम् मलयिन्दुरूपम् प्लाक्षेर्करूपमहिषाल् लाक्षेर्करूपमहिषाल् मलयिन्दुरूपम् मलयिन्दुरूपम् द्वीपे भजन्ति कुशना द्वीपे भजन्ति कुशना मणिवह्निरूपम् मणिवह्निरूपम् द्वीपे भजन्ति कुशना द्वीपे भजन्ति कुशना मणिवह्निरूपम् मणिवह्निरूपम् क्रौञ्चेम्बुरूपमथ वायु क्रौञ्चेम्बुरूपमदवायु मयं च शाके मयं च शाके क्रौञ्चेम्बुरूपमथ वायु क्रौञ्चेम्बुरूपमदवायु मयं च शाके मयं च शाके त्वां ब्रह्मरूपमयि पुष् त्वां ब्रह्मरूपमयि पुष्करनाम्नि करनाम्निलोकाः लोकाः त्वां ब्रह्मरूपमयि पुष् त्वां ब्रह्मरूपमयि करनाम्निलोकाः पुष्करनाम्नि लोकाः लाक्षेकरूपमयीशाल्मलयिन्दुरूपम् लाक्षेर्करूपमहिषाल् मलयिन्दुरूपम् द्वीपे भजन्ति कुशना मणिवह्निरूपम् द्वीपे भजन्ति कुशना मणिवह्निरूपम् क्रौञ्चेम्बुरूपमथ वायुमयं च शाके क्रौञ्चेम्बुरूपमदवायुमयं च शाके त्वां ब्रह्मरूपमयि पुष्करनाम्नि लोकाः त्वां ब्रह्मरूपमयि पुष्करनाम्नि लोकाः
लाक्षेर्करूपमयिशाल्मलयिन्दुरूपम् द्वीपे भजन्ति कुशनामनिवह्निरूपम् क्रौञ्चेम्बुरूपमथ वायुमयं च शाक्ये त्वां ब्रह्मरूपमयि पुष्करनाम्नि लोकाः सर्वैर्ध्रुवादिभिरुडु सर्वैर्ध्रुवादिभिदुडुर् प्रकरैर्ग्रहैश्च प्रकरैर्ग्रहैश्च सर्वैर्ध्रुवादिभिरुडु सर्वैर्ध्रुवादिभिदुडुर् प्रकरैर्ग्रहैश्च प्रकरैर्ग्रहैश्च पुच्चादिकेष्ववयवेश् उच्चादिकेषु वयवेश् वभिकल्प्यमानैः वभिकल्प्यमानैः पुच्चादिकेष्ववयवेश् उच्चादिकेषु वयवेश् वभिकल्प्यमानैः वभिकल्प्यमानैः त्वं शिंशुमारवपुषा वंशिंशुमारवपुषा महतामुपास्यः महतामुपास्यः त्वं शिंशुमारवपुषा वंशिंशुमारवपुषा महतामुपास्यः महतामुपास्यः सन्ध्यासुरुन्धिनरकम् सन्ध्यासुरुन्दिनरकम् मम सिन्धुषायिन् मम सिन्धुसायिन् सन्ध्यासुरुन्धिनरकम् सन्ध्यासुरुन्दिनरकम् मम सिन्धुषायिन् मम सिन्धुषायिन् सर्वैर्ध्रुवादिभिरुडु प्रकरैर्ग्रहैश्च सर्वैर्ध्रुवादिभिदुडुर्प्रकरैर्गृहैश्च पुच्चादिकेष्ववयवेष्वभिकल्प्यमानैः उच्चादिकेषु वयवेष्वभिकल्प्यमानैः त्वं शिंशुमारवपुषा महतामुपास्यः त्वं शिंशुमारवपुषा महतामुपास्यः सन्ध्यासुरुन्धिनरकं मम सिन्धुषायिन् सन्ध्यासुरुन्दिनरकम् मम सिन्धुषायिन् सर्वैर्ध्रुवादिभिरुडु प्रकरैर्ग्रहैश्च पुच्चादिकेष्ववयवेष्वभिकल्प्यमानैः त्वं शिंशुमारवपुषा महतामुपास्य सन्ध्यासुरुन्दिनरकं मम सिन्धुषायिन् पातालमूलभुविशेष पातालमूलभुविशेष तनुं भवन्तम् तनुं भवन्तम् पातालमूलभुविशेष पातालमूलभुविशेष तनुं भवन्तम् तनुं भवन्तम् लोकैककुण्डलविराजी लोकैककुण्डलविराजी सहस्रशीर्षम् सहस्रशीर्षम् लोकैककुण्डलविराजी लोकैककुण्डलविराजी सहस्रशीर्षम् सहस्रशीर्षम्
नीलाम्बरं धृतहलम् नीलाम्बरं धृतहलम् भुजगाङ्गनाभिः भुजगाङ्गनाभिः नीलाम्बरं धृतहलम् नीलाम्बरं धृतहलम् भुजगाङ्गनाभिः भुजगाङ्गनाभिः जुष्टं भजे हरगदान् जुष्टं भजे हरगदान् गुरुगेहनाथ गुरुगेहनाथ जुष्टं भजे हरगदान् जुष्टं भजे हरगदान् गुरुगेहनाथ गुरुगेहनाथ पातालमूलभुविशेषतनुं भवन्तम् पातालमूलभुविशेषतनुं भवन्तम् लोकैककुण्डलविराजिसहस्रशीर्षम् लोकैककुण्डलविराजिसहस्रशीर्षम् नीलाम्बरं धृतहलं भुजगाङ्गनाभिः नीलाम्बरं धृतहलं भुजगाङ्गनाभिः जुष्टं भजे हरगदान् गुरुगेहनाथ जुष्टं भजे हरगदान् गुरुगेहनाथ पातालमूलभुविशेषतनुं भवन्तम् लोकैककुण्डलविराजिसहस्रशीर्षम् नीलाम्बरं धृतहलं भुजगाङ्गनाभिः जुष्टं भजे हरगदान् गुरुगेहनाथ सर्वत्र गोविन्दनाम संकीर्तनं गोविन्द गोविन्द श्री गुरुवायूरप्पाचरणं नारायण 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 नारायण